CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। 12 पाठः सम्यक् वर्णप्रयोगेन ब्रह्मलोके महीयते। पृष्ठस्य दक्षिणतः एकं स्कैनर् अस्ति। एतस्य पाठस्य अधिकाधिकं ज्ञानाय स्कैन् कर्तुं शक्नुवन्ति। पृष्ठसङ्ख्या 37+100। अत्र कक्षायां छात्र अध्यापकयोर्मध्ये वार्तालापस्य चित्रं वर्णितमस्ति। छात्राः अध्यापकेभ्यः किमपि पृच्छन्तः सन्ति। अध्यापकः सावधानेन उत्तरं वदति। नमस्ते आचार्य, अद्य वयम् एकां कथां श्रोतुम् इच्छामः। कृपया कथां श्रावयति वा महोदय? अध्यापकः वदति। नमस्ते छात्राः, भवतां मनोरञ्जनार्थम् आदौ कथाश्रवणम् अनन्तरं पाठनं। तर्हि सावधानं शृण्वन्तु। देवानां राजा इन्द्रः, असुराणां च राजा आसीत् वृत्रासुरः। देवानाम् असुराणां च मध्ये सर्वदा वैरभावः भवति एव। स्वस्य बलं वर्धयितुम् इन्द्रं जेतुं च वृत्रासुरः यज्ञं कारितवान्। यज्ञे आहुतिमन्त्रः आसीत् इन्द्रशत्रुर्वधस्व इति। यज्ञावसाने वृत्रासुरो बलीभूत्वा जनान् पीडयिष्यति इति विचार्य ऋत्विजः मन्त्रे स्वरं परिवर्तितवन्तः। स्वरपरिवर्तनेन अर्थः परिवर्तितः। परिणामतः वृत्रासुरस्य स्थाने इन्द्रस्य बलं वर्धितवान्। बलवान् इन्द्रः वज्रेण वृत्रासुरं मारितवान्। पुनः छात्रा कथयन्ति, बहु सुन्दरी कथा महोदय। तर्हि वयमपि पठनकाले भाषणकाले च स्पष्टं शुद्धं च उच्चारणं कुर्मः। त्वं यथार्थं भाषसे हिमानि। शुद्धोच्चारणस्य सन्दर्भे एव अधुना एतं विषयं पठामः। कक्षायां फलकमस्ति। फलके किमपि लिखितमस्ति। आगच्छन्तु पठामः। यागबलिः। यज्ञैः पुण्यं प्राजायते, न हि यज्ञसमं तपः। यज्ञेन वर्धते नित्यं राष्ट्रं च लोकरक्षणम्। राष्ट्रभक्तिः। राष्ट्रभक्तः सदा पूज्यः। राष्ट्रस्य पालनं श्रेष्ठं, राष्ट्ररक्षणं परं तपः। वीररसः। प्रविरोधीमतो नित्यं यशसे जीवति क्षिप्तौ। पृष्ठसङ्ख्या 38+100। श्लोकः। यद्यपि बहु नाधीशे तथापि पठपुत्र व्याकरणं। स्वजनः श्वजनो माभूत्, सकलं शकलं सकृत् शकृत्। पदच्छेदः। यद्यपि बहु न अधिशे तथापि पठपुत्र व्याकरणं। स्वजनः श्वजनः मा अभूत्, सकलं शकलं सकृत् शकृत्। अन्वयः। पुत्र, यद्यपि बहु न अधिशे तथापि व्याकरणं पठ, येन स्वजनः श्वजनः इति, सकलं शकलम् इति, सकृत् शकृत् इति च मा अभूत्। भावार्थः। अयि पुत्र, यद्यपि भवान् वा बहून् विषयान् पठितुं न पारयति, तथापि व्याकरणं तु अवश्यं पठतु, येन उच्चारणसमये स्वजनः अर्थात् बन्धुः कोष्टके इत्यस्य स्थाने श्वजनः अर्थात् शुनकः इति न भवेत्। एवमेव सकृत् अर्थात् एकवारम् इत्यस्य स्थाने शकृत् अर्थात् विष्टा इति। सकलं पूर्णम् इत्यस्य स्थाने शकलं खण्डम् इति दोषपूर्णम् उच्चारणं न भवेत्। अत्र स्वजनः इत्यादीनाम् उच्चारणद्वारा एकस्य वर्णस्य उच्चारणस्य दोषेण कथं समग्रपदस्य अर्थः परिवर्तितः भवति इति दर्शितम्। श्लोकः। व्याघ्री यथा हरेत् पुत्रान्, दंष्ट्राभ्यां न च पीडयेत्, भीता पतनभेदाभ्यां तद्वत् वर्णान् प्रयोजयेत्। पदच्छेदः।
व्याघ्री यथा हरेत् पुत्रान् द्रंष्ट्राभ्यां न च पीडयेत् भीता पतन भेदाभ्यां तद्वत् वर्णान् प्रयोजयेत्। अन्वयः यथा पतन भेदाभ्यां भीता व्याघ्री द्रंष्ट्राभ्यां पुत्रान् हरेत् न च पीडयेत् तद्वत् कोष्ठके जनः वर्णान् प्रयोजयेत्। भावार्थः व्याघ्री स्वशिशुं दन्तैः नयति, तस्याः दन्ताः अतीव तीक्ष्णाः भवन्ति, अतः सा शिशुं तथा न गृह्णाति येन शिशुः क्षतः भवेत्। एवमेव तथा न गृह्णाति येन शिशुः पतेत्। वर्णानाम् उच्चारणम् अपि तथैव कर्तव्यम्। वर्णोच्चारणम् अति कठोररूपेण अति शैथिल्येन वा न कर्तव्यम्। अत्र पश्यन्तु, वामभागे एका व्याघ्री स्वपुत्रं दन्तेन गृहीतवान्, तथा च दक्षिणभागे कश्चन बालकः पुस्तकेन सह पठन् अस्ति। पृष्ठसङ्ख्या 39+100। श्लोकः। एवं वर्णाः प्रयोक्तव्या नाव्यक्ता न च पीडिताः सम्यक् वर्णप्रयोगेण ब्रह्मलोके महीयते। पदच्छेदः। एवं वर्णाः प्रयोक्तव्याः न अव्यक्ताः न च पीडिताः सम्यक् वर्णप्रयोगेण ब्रह्मलोके महीयते। अन्वयः एवं अव्यक्ताः पीडिताः च वर्णाः न प्रयोक्तव्याः सम्यक् वर्णप्रयोगेण कोष्ठके सः ब्रह्मलोके महीयते। भावार्थः वर्णानाम् उच्चारणसमये इदम् अवधेयं यत् वर्णाः स्पष्टतया स्वाभाविकरूपेण च उच्चारणीयाः, येन श्रोता वक्तुः भवान् सम्यक्तया अवगच्छति। एवं सावधानम् उच्चारणशीलः समाजे सम्मानं प्राप्नोति। श्लोकः। माधुर्यमक्षरं व्यक्तिः पदच्छेदस्तु सुस्वरः धैर्यं लय समर्थं च षडेते पाठका गुणाः। पदच्छेदः। माधुर्यम् अक्षरव्यक्तिः पदच्छेदः तु सुस्वरः धैर्यं लयसमर्थं च षड् एते पाठका गुणाः। अन्वयः माधुर्यम् अक्षरव्यक्तिः पदच्छेदः तु सुस्वरः धैर्यं लयसमर्थं च एते षट् पाठकाः गुणाः कोष्ठके भवन्ति। मधुरेण स्पष्टम् उच्चारणम् अपेक्षितस्थाने पदच्छेदः सर्वेषां श्रवणयोग्येन समुचितस्वरेण कथनं सन्देहं विना पठनाय धैर्यं विषये च तल्लीनता इति एते उत्तमस्य पाठकस्य षड् गुणाः भवन्ति। पठनम् इति कौशलं सम्पादितुं वयम् एतान् गुणान् वर्धयामः। पृष्ठसङ्ख्या 40+100। श्लोकः। गीति शीघ्री शिरःकम्पी तथा लिखितपाठकः अनर्थज्ञो अल्पककण्ठश्च षडेते पाठकधमाः। पदच्छेदः। गीति शीघ्री शिरःकम्पी तथा लिखितपाठकः अनर्थज्ञः अल्पकण्ठः च षड् एते पाठकाधमाः। अन्वयः गीति शीघ्री शिरःकम्पी लिखितपाठकः अनर्थज्ञः अल्पकण्ठः च एते षड् पाठकाधमाः भवन्ति। भावार्थः यः जनः गीतगानम् इव पठति, शीघ्रं शीघ्रं वेगेन वा पठति, मस्तकदोलनं कृत्वा पठति, यः जनः लिखित्वा लिखित्वा पठति, अर्थबोधं विना पठति, मन्दस्वरेण पठति, सः अधमपाठकः इति उच्यते। अतः पठनकाले वयम् एतान् दोषान् परिष्कृत्य पठामः चेत् आदर्शपाठकाः भवामः। वयं शब्दार्थान् जानीमः। अत्र 5 कोष्ठाः सन्ति। प्रथमे शब्दः, द्वितीये अर्थः, तृतीये हिन्दी, चतुर्थे इंग्लिश, पंचमे मातृभाषया अर्थं लिखत। शब्दः ऋत्विजः, अर्थः पुरोहिताः, हिन्दी पुरोहित, इंग्लिश priests.
मातृभाषायाम् अर्थं लिखत। शब्दः करतालम्। अर्थः करताडनध्वनिः। हिंदी ताली। इंग्लिश क्लैप। स्वमातृभाषायां लिखत। शब्दः अधीशे। अर्थः पठसि। हिंदी तुम पढ़ते हो। इंग्लिश यू रीड। स्वमातृभाषायां लिखत। अर्थः श्वजनः। अर्थः शुनकः। हिंदी कुत्ता। इंग्लिश डॉग। स्वमातृभाषायां लिखत। शब्दः सकलम्। अर्थः संपूर्णम्। हिंदी पूरा। इंग्लिश एंटायर। स्वमातृभाषायां लिखत। शब्दः शकलम्। अर्थः खंडम्। हिंदी टुकड़ा। इंग्लिश फ्रेजमेंट। स्वमातृभाषायां लिखत। शब्दः सकृत्। अर्थः एकवारम्। हिंदी एकवार। इंग्लिश वंस। स्वमातृभाषायां लिखत। शब्दः शकृत्। अर्थः मलम्। हिंदी विष्टा। कोष्ठके मल। इंग्लिश फैसेस। स्वमातृभाषायां लिखत। शब्दः अव्यक्ताः। अर्थः अस्पष्टाः अल्पप्रयत्नयुक्ताः। हिंदी अस्पष्ट आवश्यकता से कम प्रयत्न करना। इंग्लिश अनक्लियर कोष्ठके यूजेस ऑफ लेस एफर्ट एस सपोज्ड टू बी यूज्ड। स्वमातृभाषायां लिखत। पृष्ठसंख्या 140+100। अत्रापि पञ्चकोष्ठाः सन्ति। प्रथमे कोष्ठे शब्दः, द्वितीये कोष्ठे अर्थः, तृतीये कोष्ठे हिंदी, चतुर्थे कोष्ठे इंग्लिश, पंचमे च मातृभाषया अर्थं लिखत। शब्दः पीडिताः। अर्थः बाधिताः। कोष्ठके अधिकप्रयत्नयुक्ताः। हिंदी पीड़ित। कोष्ठक में आवश्यकता से अधिक प्रयत्न से युक्त। इंग्लिश unclear, usage of less effort as supposed to be used. स्वमातृभाषायां लिखत। शब्दः महीयते। अर्थः पूज्यते, सम्मानं लभते। हिंदी सम्मानित होता है। इंग्लिश हॉनर्ड, रेस्पेक्टेड। स्वमातृभाषायां लिखत। शब्दः व्याघ्री। अर्थः शार्दूला। कोष्ठके स्त्रीव्याघ्रः। हिंदी बाघिन। इंग्लिश टिग्रेश। स्वमातृभाषायां लिखत। शब्दः दंष्ट्राभ्याम्। अर्थः दंताभ्याम्। हिंदी दांतों से। इंग्लिश विथ द फैंग्स। स्वमातृभाषायां लिखत। शब्दः पीडयेत्। अर्थः हिंसनं कुर्यात्। हिंदी कष्ट दे। इंग्लिश मे कॉज पेन। स्वमातृभाषायां लिखत। शब्दः भीताः। अर्थः भयेन पूरिताः। हिंदी डरी हुई। इंग्लिश अफ्रेड। स्वमातृभाषायां लिखत। शब्दः प्रयोजयेत्। अर्थः उच्चारणं प्रयोगं कुर्यात्। हिंदी उच्चारण प्रयोग कर सकता है। इंग्लिश मे प्रोनाउंसेस अप्लाई। स्वमातृभाषायां लिखत। शब्दः माधुर्यम्। अर्थः मधुरभावः। हिंदी मिठास, माधुर्यपूर्ण। इंग्लिश स्वीटनेस। स्वमातृभाषायां लिखत। शब्दः अक्षरव्यक्तिः। अर्थः अक्षराणां स्फुटतया उच्चारणम्। हिंदी अक्षरस्पष्टता। इंग्लिश क्लैरिटी ऑफ लेटर्स। स्वमातृभाषायां लिखत। शब्दः सुस्वरः। अर्थः शोभनः स्वरः। हिंदी मधुरस्वर। इंग्लिश प्लीजेंट वॉइस। स्वमातृभाषायां लिखत। शब्दः धैर्यम्। अर्थः विश्वासः। हिंदी
आत्मविश्वास, इंग्लिश करेज, सेल्फ कॉन्फिडेंस। स्वमातृभाषायां लिखत। शब्दः पाठकाः, अर्थः पठनसम्बन्धिनः, हिंदी पढ़ने से संबंधित, इंग्लिश रिलेटेड टू रीडिंग। स्वमातृभाषायां लिखत। शब्दः शीघ्री, अर्थः यह वेगेन पठति, हिंदी तेज गति से पढ़ने वाला, इंग्लिश फास्ट रीडर। स्वमातृभाषायां लिखत। शब्दः शिरः कंपी, अर्थः यह शिरः चालयन् पठति, हिंदी सिर हिलाकर पढ़ने वाला, इंग्लिश वन हु नोट्स हेड एंड रीड्स। स्वमातृभाषायां लिखत। शब्दः अनर्थज्ञः, अर्थः यह अर्थं न जानाति, हिंदी जो अर्थ नहीं जानता, इंग्लिश हु डज नॉट अंडरस्टैंड मीनिंग। स्वमातृभाषायां लिखत। शब्दः अल्पकंठः, अर्थः दुर्बलध्वनियुक्तः, हिंदी धीमे स्वर वाला, इंग्लिश वीक वॉइस्ड। स्वमातृभाषायां लिखत। पृष्ठसंख्या 240+100। अत्र इदम् अवधेयम्। शिक्षा, कल्प, व्याकरण, निरुक्त, छन्दः, ज्योतिषम् इति 6 वेदांगानि सन्ति। वेदांगानि। प्रथमे शिक्षा। शिक्षाग्रन्थेषु वर्णानाम् उच्चारणविधिः, स्वराः, विरामः च वर्णिताः सन्ति। द्वितीये कल्पः। कल्पग्रन्थेषु यज्ञादीनां क्रियाविधेः वर्णनम् अस्ति। तृतीये व्याकरणम्। व्याकरणग्रन्थेषु भाषायाः नियमाः सन्ति। चतुर्थे निरुक्तम्। अस्मिन् शास्त्रे शब्दानां व्युत्पत्तिः वर्तते। पंचमे छन्दः। अस्मिन् शास्त्रे मात्रा, ताल इत्यादि दृष्ट्या गायनसम्बद्धं वर्णनम् अस्ति। षष्ठे ज्योतिषम्। अस्मिन् शास्त्रे सूर्य, चन्द्र इत्यादीनां नक्षत्राणां गतेः एवं तेषां प्रभावस्य वर्णनम् अस्ति। अभ्यासात् जायते सिद्धिः। प्रथमः पाठे विद्यमानानां श्लोकानाम् उच्चारणं, स्मरणं, लेखनं च कुरुत। द्वितीयः अधोलिखितानां प्रश्नानाम् एकपदेन उत्तराणि लिखत। क पाठकाः केषां सम्यक् प्रयोगं कुर्युः, रिक्तस्थानं पूरयत। ख किम् अवश्यमेव पठनीयं, रिक्तस्थानं पूरयत। ग ब्रह्मलोके केन सम्मानं भवति, रिक्तस्थानं पूरयत। घ अधमाः पाठकाः कति भवन्ति, रिक्तस्थानं पूरयत। ङ धैर्यं केषां गुणः, रिक्तस्थानं पूरयत। पृष्ठसंख्या 340+100। तृतीयः अधोलिखितानां प्रश्नानां पूर्णवाक्येन उत्तराणि लिखत। क व्याघ्री द्रष्टाभ्यां केन नयति, रिक्तस्थानं पूरयत। ख वर्णाः कथं प्रयोक्तव्याः, रिक्तस्थानं पूरयत। ग पाठकानां षड्गुणाः के भवन्ति, रिक्तस्थानं पूरयत। घ के अधमाः पाठकाः भवन्ति, रिक्तस्थानं पूरयत। ग स्वजनः, श्वजनः और एक बार ग स्वजनः, श्वजनः च इत्यनयोः अर्थदृष्ट्या कः भेदः, रिक्तस्थानं पूरयत। च सकलं, शकलं च इत्यनयोः अर्थदृष्ट्या कः भेदः, रिक्तस्थानं पूरयत। चत्वारः अधोलिखितानि लक्षणानि पाठकस्य गुणाः वा दोषाः वा इति विभजयत। अत्र लिखितमस्ति अक्षरव्यक्तिः, शीघ्री, लिखितपाठकः, लयसमर्थम्, अनर्थः, अल्पकण्ठः, माधुर्यं, गीति, पदच्छेदः, शिरः कंपी, अनर्थज्ञः,
धैर्यं सुस्वरः। अत्र सारणी अस्ति, एकत्र विहितमस्ति गुणाः, एकत्र दोषाः। यथा अक्षरव्यक्तिः गुणाः सन्ति, दोषाः शीघ्रे इति दोषाः भवन्ति। एवमेव रिक्तस्थानानि पूरयन्तु। अत्र पश्यन्तु सारण्याः उभयस्मिन् भागे छात्राः पठन्तः सन्ति। वामभागे एका बालिका पठन्ती अस्ति, दक्षिणभागे कश्चन बालकः पठनस्ति। पृष्ठसङ्ख्या 44+100। पञ्चमः श्लोकानुसारं रिक्तस्थानानि उचितैः पदैः पूरयत। क भीता रिक्तस्थानं तद्वद् वर्णान् प्रयोजयेत्। ख रिक्तस्थानं लयसमर्थं च षडेते पाठका गुणाः। ग गीति शीघ्रे रिक्तस्थानं तथा लिखितपाठकः। घ एवं वर्णाः प्रयोक्तव्या नाव्यक्ता न च रिक्तस्थानं पूरयत। ग स्वजनः रिक्तस्थानं माभूत् सकलं शकलं सकृत् शकृत्। षष्ठः अधोलिखितानि वाक्यानि सत्यं वा असत्यं वा इति लिखत। यथा पदच्छेदः पाठकानां गुणः अस्ति, रिक्तस्थाने अस्ति सत्यम् असत्यं, किम् उचितं तत् योजयन्तु। क गानसहितपठनं पाठकानां दोषः भवति, रिक्तस्थानं पूरयन्तु। ख माधुर्यं नाम अक्षराणाम् उच्चारणे स्पष्टता अस्ति, रिक्तस्थानं पूरयत। ग शकृत् नाम एकवारम् इति अर्थः अस्ति, रिक्तस्थानं पूरयत। घ अव्यक्ताः वर्णाः प्रयोक्तव्याः भवन्ति, रिक्तस्थानं पूरयत। ग व्याघ्री यथा पुत्रान् हरति तथा वर्णान् प्रयोजयेत्, रिक्तस्थानं पूरयत। योग्यताविस्तरः। क अक्षरमात्रपरिवर्तनेन अर्थपरिवर्तनं भवति। यथा मित्रं कोष्टके बन्धुः, पुनः मित्रः तस्य अर्थः सूर्यः, फलं तस्य अर्थः आम्रादिफलं, फलं तस्य अर्थः मांसः, पुरुषः तस्य अर्थः जनः, परुषः तस्य अर्थः कठोरः, अवदानं तस्य अर्थः योगदानम्, अवधानं तस्य अर्थः एकाग्रता, प्रतिपलं तस्य अर्थः प्रतिक्षणं, प्रतिफलं तस्य अर्थः परिणामः, नदति तस्य अर्थः ध्वनिं करोति, नुदति तस्य अर्थः प्रेरयति, ददाति तस्य अर्थः दानं करोति, दधाति तस्य अर्थः धारणं करोति। अत्र पश्यन्तु दक्षिणे भागे एकं चित्रमस्ति, तत्र द्वे मित्रे वार्तालापं कुरुतः। पृष्ठसङ्ख्या 45+100। ख निम्नलिखितान् श्लोकान् अपि स्मरत। आलस्यात् मूर्खसंयोगाद्, भयाद् रोगनिपीडनात्, अत्याशक्त्याच्च मानाच्च, षड्भिर्विद्या विनश्यति। एषः श्लोकः माण्डूक्यशिक्षायाम् अस्ति। जलमभ्यासयोगेन शैलानां कुरुते क्षयं, कर्कशानां मृदुस्पर्शं किमभ्यासात् न साध्यते। एषः श्लोकः याज्ञवल्क्यशिक्षायाम् अस्ति। येषां तीर्थागता विद्या नित्यमभ्यासवर्तिता, ते भवन्ति दुराधर्षाः ससिंहाः इव पर्वताः। एषः श्लोकः माण्डूक्यशिक्षायाम् अस्ति। काकचेष्टो बकध्यानः श्वाननिद्रस्तथैव च, अल्पाहारी गृहत्यागी विद्यार्थी पञ्चलक्षणः। एषः श्लोकः लोकप्रचलितश्लोकः। यथा खननखनित्रेण नरो वार्यधिगच्छति, तथा गुरुगतां विद्यां शुश्रूषुरधिगच्छति। एषः श्लोकः याज्ञवल्क्यशिक्षायाम् अस्ति। छन्दः पादौ तु वेदस्य, हस्तौ कल्पोऽथ पठ्यते, ज्योतिषामयनं चक्षुः निरुक्तं श्रोतमुच्यते। शिक्षाघ्राणं तु वेदस्य, मुखं व्याकरणं स्मृतं, तस्मात् साङ्गमधीत्यैव ब्रह्मलोके महीयते। एषः श्लोकः
पाणिनीयशिक्षाकारिकायाम् अस्ति। परियोजनाकार्यम् कक्षायां श्लोकोच्चारणप्रतियोगितायां स्थापयित्वा निर्मितः सूच्यनुगुणम् उच्चारणम् अवलोकनीयम्। अत्र के गुणाः दोषाः च जाताः इति अधः लिखितः। अधः सारणी अस्ति, एकत्र गुणाः एकत्र दोषाः एवं लेखनीयम् इति 12 पाठः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकं। वाचनस्वरः प्रसीदरञ्जनमेहरः। ध्वन्याङ्कनम् एकान्तवसिष्ठः। निर्माणसहयोगः कुसुमलता। निर्देशनं तथा निर्माणं विमलेशचौधरी। एवं च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।